एवं प्राप्ते अभिधीयते दृश्यते तु इति तुशब्दात् पक्षो विपरिवर्तते पूर्वपक्षः यो वर्तते तस्य विपरिवर्तनं नाम तद्विरुद्धरूपेण उपपादनम् यदुक्तं जगतः ब्रह्मविलक्षणत्वेन ब्रह्मोपादानत्वं न सम्भवति इति तदयुक्तम् जगत् ब्रह्मविलक्षणं वर्तते ब्रह्म तु चेतनं चैतन्यविशिष्टं जगत्तु चेतनाचेतनविशिष्टं तत्र अचेतनांशः एव प्रचुररूपेण वर्तते अतः विलक्षणस्य जगतः ब्रह्मकारणं न भवितुमर्हति ब्रह्मणः उपादानत्वं न सम्भवति इति यदुक्तं तत् अयुक्तम् इति यदुक्तं तदयुक्तं विलक्षणयोऽपि अपि कार्यकारणभावः दृश्यते विलक्षणयोः अपि कार्यकारणभावः दृश्यते कार्यकारणभावस्य दर्शनात् इत्यर्थः विलक्षणयोः अपि कार्यकारणभावदर्शनात् विलक्षणयोः कार्यकारणभावः पूर्वमेव उक्तः अपि गोमयात् वृश्चिकोत्पत्तिः इत्यादिषु दृश्यते हि साक्षी माक्षिकादेः विलक्षणस्य क्रिम्यादेः तस्मादुत्पत्तिः माक्षिकादेः विलक्षणस्य क्रम्यादेः तस्मात् उत्पत्तिः विलक्षणस्य मक्षिकसम्बन्धी कृमिः तस्य उत्पत्तिर्भवति नाना तत्तु प्रोक्तं खलु अचेतनांशे एव कार्यः इति मक्षिकोत्पत्तिरस्ति परन्तु मक्षिकोत्पत्तिः तद्गतचेतनांशात् भवति इत्येवं रूपेण उच्यते चेत् ननु उक्तम् अचेतनांशे एव कार्यकारणभावात् तत्र सालक्षण्यं सत्यमुक्तम् अचेतनांशे एव तत्र कार्यकारणभावः अतः मक्षिकोत्पत्तिः इति चेत् तद्गत अचेतनांशे कार्यकारणभावः तद्गत चेतनांशेऽपि कार्यकारणभावः एवं रूपेण वक्तुं शक्यते सत्यमुक्तं न तावता कार्यकारणयोः भवदभिमतकथालक्षण्यसिद्धिः तावतापि कार्यकारणयोः भवता यदुक्तं सालक्षण्यमिति यथा घटात् शरावादीनां मृण्मयानाम् उत्पत्तिः इति तद्वत् भवदभिमत कार्यसालक्षण्यं न सिद्ध्यति यथा कथञ्चित् सालक्षण्ये सर्वस्य सर्वसालक्षण्ये सालक्षण्येन सर्वस्मात् सर्वोत्पत्तिप्रसङ्गभयात् वस्तुनः वस्त्वन्तराद् व्यावृत्तिहेतुभूतस्य आकारस्य अनुवृत्तिः सालक्षण्यं भवताभ्युपेतम् यथा कथञ्चित् सालक्षण्ये सर्वस्य सर्वसालक्षण्येन सर्वस्मात् सर्वोत्पत्तिप्रसङ्गभयात् यथा कथञ्चित् सालक्षण्यम् इति चेत् सर्वत्रापि सालक्षण्यं वर्तते अन्ततो गत्वा वस्तुत्वेन सालक्षण्यमस्ति एव यत्र वस्तुत्वेन सालक्षण्यं वर्तते तत्र तस्मात् तदुत्पत्तिः इति वक्तव्यम् आपतति नाम सर्वस्मात् सर्वोत्पत्तिः इत्यर्थः नाम तन्तुभ्यः अपि घटोत्पत्तिः इति स्यात् तन्तु घटयोः सालक्षण्यमस्ति सत्तात्वेन रूपेण वस्तुत्वेन रूपेण अतः यं कमपि
लक्षणम् उपादाय समानं लक्षणम् उपादाय सालक्षण्यम् उपपादयितुं न शक्यते। एवम् उपपाद्यते चेत् सर्वस्मात् सर्वोत्पत्तिः, तन्तुभ्यः अपि घटोत्पत्तिः, घटेभ्यः अपि अन्यस्य कस्यापि उत्पत्तिः इति स्यात्। तथा वस्तुनः वस्त्वन्तराद् व्यावृत्ति हेतुभूतस्य आकारस्य अनुवृत्तिः सालक्षण्यम्। वस्तुनः किं वक्तव्यं? वस्तु अपरस्मात् वस्तुतः कथं भिन्नम्? एतस्मात् लक्षणात्, असाधारणधर्मरूपात् लक्षणात्, तदानीं तादृश असाधारणरूपधर्मसालक्षण्यं भवता अभ्युपेतं। तद्भवता वक्तव्यमेव। सर्वस्मात् सर्वसालक्षण्यम् इत्येवं रूपेण चिन्त्यते चेत् सर्वस्मात् सर्वोत्पत्तिः इति स्यात्। अतः भवता अपि किमभ्युपेतम् इति चेत् यद् वस्तुन्तराद् व्यावृत्तिः हेतुभूतस्य आकारस्य अनुवृत्तिः, तदेव भवता अपि वक्तव्यम्। स तु नियमः माक्षिकादिभ्यः कृम्याद्युत्पत्तौ न दृश्यते इति ब्रह्मविलक्षणस्यापि जगतः ब्रह्मकार्यत्वं न अनुपपन्नम्। स तु नियमः माक्षिकादिभ्यः कृम्यादुत्पत्तौ, मक्षिकासम्बन्धिभ्यः कृम्यादीनाम् उत्पत्तिर्भवति, तत्तु न दृश्यते इति वक्तव्यम्। तदानीं ब्रह्मविलक्षणस्यापि जगतः ब्रह्मकार्यत्वं न अनुपपन्नम्। जगत् ब्रह्मविलक्षणम्, अतः जगत् ब्रह्मविलक्षणं चेत् तदानीं ब्रह्मकार्यत्वं जगतः नोपपद्यते इति वक्तव्यं भवति। न हि मृद्धिरण्यघटमुकुटादिष्वयः वस्त्वन्तरव्यावृत्तिहेतुभूत असाधारण आकार अनुवृत्तिः माक्षिक गोमय कृमि वृश्चिकादिषु दृश्यते। पश्यन्तु, मृत् हिरण्यं घटः मुकुटं, मृदा घटः जायते, हिरण्यात् मुकुटं जायते। तत्र मृत्वस्य अनुवृत्तिरस्ति, अपरत्र हिरण्यत्वस्य अनुवृत्तिरस्ति। तद्वत् वस्त्वन्तरव्यावृत्तिहेतुभूत असाधारण आकार अनुवृत्तिः माक्षिक गोमय कृमिवृश्चिकादिषु अनुदृश्यते। माक्षिकं तस्मात् कृमिः, एवञ्च गोमयात् वृश्चिकं। तत्र वस्त्वन्तरव्यावृत्तहेतुभूत असाधारण आवृत्तेः असाधारण आकार अनुवृत्तिः नास्ति। वस्त्वन्तरव्यावृत्त आकारानुवृत्तिः, आकारः कः? एकत्र माक्षिकत्वम्, अपरत्र गोमयत्वम्। गोमयत्वस्य अनुवृत्तिः वृश्चिके नास्ति, माक्षिकत्वस्य अनुवृत्तिः कृम्यां नास्ति। अतः तदपि दृश्यते खलु। कृम्याद्युत्पत्तौ अपि माक्षिकादिभ्यः कृम्याद्युत्पत्तौ अपि दृश्यते। एवं दर्शनादपि हेतोः तादृश अनुवृत्तिः भवेदेव इति नियमः नास्ति। नाम सालक्षण्यं भवेदेव इति नियमः नास्ति। पुनः यदि कार्यभूतात् जगतः कारणभूतं ब्रह्म विलक्षणं, तर्हि कार्यकारणयोः द्रव्यान्तरत्वेन कारणे परस्मिन् ब्रह्मणि कार्यं जगत् न विद्यते इति असतः एव जगतः उत्पत्तिः प्रसज्यते इति चेत् नैतदेवम्। कार्यं जगत्, कारणं ब्रह्म, कारणभूतं ब्रह्म, तस्मात् जगत् जायते। तर्हि कार्यं कारणम् उभयमपि भिन्नमेव, द्रव्यान्तरमेव।
ब्रह्म तो ईश्वर रूपं द्रव्यं, कार्यं तु जगत् चेतनाचेतनात्मकम् एतत्। तदानीं कारणात् कार्यं भिन्नमेव इत्यभूत्। कार्ये कारणस्य अनुवृत्तिर्नास्ति इत्यर्थः। नाम ब्रह्मत्वस्य अनुवृत्तिः नास्ति इत्यर्थः। एवं यदि अनुवृत्तिः नास्ति तर्हि कार्यं कारणात् द्रव्यान्तरम् इत्यभूत्। द्रव्यान्तरम् इति भवति चेत् यद् द्रव्यान्तरत्वं भवति चेत् कारणे परस्मिन् ब्रह्मणि कार्यं जगत् न विद्यते इत्यर्थः। जगत् कारणे नास्ति इत्यर्थः। तदानीम् असदेव उत्पद्यते इत्यर्थो भवति। सत्कार्यवादः न भवति, असत्कार्यवादः एव भवति। योऽयम् असत्कार्यवादः नैयायिकानां। कारणे विद्यमानस्यैव कार्ये आविर्भावः, विद्यमानस्यैव तैलस्य उत्पत्तिः भवति। तिले कारणं तु तिलं, तत्र तु तैलमस्ति। विद्यमानस्यैव कार्यान्तर द्रव्यान्तरत्वेन रूपेण तैलरूपेण भवति। अत्र तु कारणात् सर्वदा कार्यं विलक्षणम् इति चेत् तदानीं कारणे कार्यं नास्ति इत्यर्थः। तदानीम् असतः एव उत्पत्तिः इति खलु भवति। असतः एव जगतः उत्पत्तिः भवति, प्रसज्यते। असदिति चेत् असदिति असत्कार्यस्यैव उत्पत्तिः। कार्यस्य कारणे असतः एव उत्पत्तिः इति भवति खलु इति चेत् न प्रतिषेधमात्रत्वात् इति चेत् नैतदेवं कार्यकारणयोः सालक्षण्यनियमप्रतिषेधमात्रमेव हि पूर्वसूत्रे अभिप्रेतं। दृश्यते तु इत्यनेन कार्यकारणयोः सालक्षण्यं भवितव्यम् इत्याकारकः नियमः नास्ति इत्येतदेव अभिप्रेतम्। न तु कारणे कार्यं न भवेदिति। मृत् कारणं, घटः कार्यः। घटशरावादिरूपेण विद्यमानस्वरूपादिकं कारणे घटे मृति वर्तते एव। विद्यमानत्वादेव हेतोः आविष्कारः भवति, अविद्यमानस्य न। तिले तैलं वर्तते, अतः व्यापारविशेषेण प्रक्रियाविशेषादिकं भवति चेत् तैलम् इत्याकारकं तस्मात् उत्पन्नं भवति। अतः कार्यकारणयोः, कारणं तु घनीभूतं द्रव्यं, कार्यं तु तैलं द्रवीभूतं द्रव्यं। तयोः सालक्षण्यं भवितव्यम् इति तु न नियमः इत्येव अभिप्रायः। तत्र कारणे कार्यं न भवितव्यम् इति तु न उच्यते। अतः वदति नैतदेवं कार्यकारणयोः सालक्षण्यनियमप्रतिषेधमात्रमेव हि पूर्वसूत्रे अभिप्रेतं। प्रतिषेधमात्रत्वात् तस्य सूत्रस्य अभिप्रायः सालक्षण्यप्रतिषेधमात्रमेव, न तु असत्कार्यवादः। न तु कारणात् कार्यस्य द्रव्यान्तरत्वं, कारणात् कार्यम् इत्याकारकं द्रव्यान्तरं भवितव्यम् इत्येवं रूपेण नोच्यते। कारणभूतं ब्रह्मैव स्वस्मात् विलक्षण जगदाकारेण परिणमते। कारणभूतं जगत्, कारणभूतं ब्रह्म, तद् ब्रह्मैव जगद्रूपेण परिणमते। विकारं प्राप्नोति, आकारान्तरं प्राप्नोति, द्रव्यान्तरत्वेन रूपेण प्रतीतं भवति। यथा विद्यमानमेव तैलं तिलात् तैलरूपेण द्रवीभूतद्रव्यान्तरत्वेन रूपेण प्रतीतं भवति। तिलमेव तैलमभवत्,
ब्रह्मैव जगद्रूपेण अभवत् यद् आकारान्तरं प्राप्तं द्रव्यान्तरत्वेन रूपेण प्रतीतमभूत् कारणात् कार्यान्न तु यद् कारणभूतं ब्रह्मैव स्वस्माद् विलक्षणजगदाकारेण कारणावस्थायां सूक्ष्मरूपेण आसीत् तदिदानीं स्थूलरूपेण अभवत् इत्यर्थः विलक्षणजगदाकारेण परिणमते इत्येतत्तु न परित्यक्तम् कृमिवाक्षिकयोरपि सति च वैलक्षण्ये कुण्डलहिरण्ययोरिव द्रव्यैक्यम् अस्त्येव कृमिमाक्षिकयोरपि माक्षिकात् कृम्यादुत्पत्तिः माक्षिकात् कृम्याद्युत्पत्तिः माक्षिकमेव कृमिरूपेण अभवत् द्रव्यान्तरत्वेन रूपेण भवति यत् तत्र विलक्षणता सति च वैलक्षण्ये कुण्डलहिरण्ययोरपि द्रव्यैक्यमेव कृमि माक्षिकं तयोः वैलक्षण्यं वर्तते एवं कुण्डलं भवति हिरण्यात् किं तत्र द्रव्यम् एकं नास्ति वा एकमेव द्रव्यं किं द्रव्यं हिरण्यं द्रव्यैक्यमस्त्येव ब्रह्मैव जगदात्मना परिणतमभूत् तर्हि द्रव्यैक्यमस्ति किं तदपि ब्रह्मैव एदमपि ब्रह्मैव तत्र एकं लक्षणं वर्तते अत्र एकं लक्षणं वर्तते तत्र कारणलक्षणं वर्तते अत्र कार्यलक्षणं वर्तते तत्र कारणलक्षणं यदा भवति तदानीं सूक्ष्मरूपेण भवति कार्यलक्षणम् इति यदा भवति तदानीं स्थूलरूपेण भवति विस्तृतं भवति हिरण्यावस्थायां हिरण्यपिण्डरूपेण भवति कुण्डलावस्थायाम् आभरणरूपित आकारान्तरं प्राप्य विद्यमानं भवति द्रव्यम् एकमेव ब्रह्मैव हिरण्यमेव एवं कृमि माक्षिकयोरपि सति वैलक्षण्ये कुण्डलहिरण्ययोरिव द्रव्यैक्यम् अस्त्येव यथा कुण्डलहिरण्ययोः द्रव्यैक्यं वर्तते तथा कृमिमाक्षिकयोः अपि द्रव्यैक्यं वर्तते एव माक्षिकमपि एकं चेतनद्रव्यं कृमिः अपि एकं चेतनद्रव्यं तस्मादेव तस्य उत्पत्तिः परन्तु माक्षिकः अन्यः कृमिः अन्यः तस्य आकारः अन्यः अस्य आकारः अन्यः एवं ब्रह्म आकारः अन्यः जगदाकारः अन्यः ब्रह्म आकारः सूक्ष्माकारः कारणाकारः जगदाकारः स्थूलाकारः तयोः उभयोः अपि ज्ञायते द्रव्यैक्यं वर्तते एव यद्यपि उभयं विलक्षणं तस्य लक्षणमन्यत् अस्य लक्षणमन्यत् विलक्षणयोः अपि कार्यकारणभावः वर्तते द्रव्यैक्यमपि सम्भवत्येव अतः तत्र यदुक्तं द्रव्यान्तरत्वं न सम्भवति इत्येवं रूपेण कारणे कारणम् कारणे कार्यस्य असत्वमेव इत्येवं रूपेण भवति इति यदुक्तं तत् न सम्भवति तत् केवलं सालक्षण्यप्रतिषेधमात्रं तत् असदि चेत् न प्रतिषेधमात्रत्वात् अत्र पुनः चोदयति अपीतौ तद्वत्प्रसङ्गात् असमञ्जसम् अपीतौ इति अपीतिपूर्वकसृष्ट्यादेः प्रदर्शनार्थम् अपीतौ अप्ययः लयः अपीतिपूर्वकसृष्टिः लयपूर्वकसृष्टिः इत्यर्थः
तत्र श्रुतिवाक्यमेव वर्तते। सतेव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् आत्मा वा इदमेक एवाग्र आसीत्। हे सौम्य इति संबोधनम्। इदं कार्यरूपं जगत् अग्रे यद् सत् सदैव आसीत्। सत् किं तत्? आत्मा आत्मारूपेण आसीत्। आत्मा वा आत्मा एव इदम् एकमेव आसीत्, अग्रे आसीत्, सृष्टेः आदौ आसीत् इति। सृष्ट्यादौ सृष्टिः तस्मात् आदिः इति चेत् कारणावस्था इत्यर्थः। तदानीं सच्छब्दवाच्यमासीत्, तदानीम् आत्मशब्दवाच्यमासीत्, नाम तदेव ब्रह्म आसीत् इत्यर्थः। इत्यादिषु अप्ययावस्था उपदेशपूर्वकत्वदर्शनात् सृष्ट्यादेः अप्ययावस्थोपदेशपूर्वकत्वात्। अप्ययावस्था तदेव अनन्तरम् अहमेव बहुभवेयम् इति ऐक्षता इति वदति। बहुभवेयम् इति सङ्कल्पमकुरुता इत्यर्थः। सङ्कल्पं कृत्वा बहु भवति। एवम् अन्ते पुनः अपीतौ अप्यये एकत्वं प्राप्नोति इत्येवं रूपेण वदति। सृष्टिः अप्ययावस्था उपदेशपूर्वकम् इत्येवं रूपेण दृश्यते। यदि कार्यकारणयोः द्रव्यैक्यम् अभ्युपेतं तदा कार्यस्य जगतः ब्रह्मणि अप्ययसृष्ट्यादिषु सत्सु ब्रह्मण एव तत्तदवस्थान्वयः इति कार्यगताः सर्वे एव पुरुषार्थाः ब्रह्मणि प्रसज्येरन् सुवर्ण इव कुण्डलगतविषगता विशेषाः। ततश्च वेदान्तवाक्यं सर्वम् असमञ्जसं स्यात्। अपीतौ तद्वत् प्रसंगात्। यदि अपीतिः सृष्टिपूर्वक अपीतिः, अप्ययः नाम लयः, लयपूर्वक सृष्टिः एव उच्यते। अथवा लयावस्थां प्राप्तस्यैव तस्य सृष्टिः विस्तारः उच्यते। कस्य? तस्य परब्रह्मतत्त्वस्य। तदानीं तस्यैव एवं रूपेण अवस्थानमिति चेत् कारणगताः अपि दोषाः कार्ये प्रसज्येरन्। कार्यकारणयोः यदि एकत्वं, कारणात् कार्यं भिन्नं नास्ति, द्रव्यम् एकमेव, ब्रह्मैव बहु अभवत्, हिरण्यमेव कुण्डलमुकुटादिरूपेण अभवत्, मृदेव घटशरावादिरूपेण अभवत्, द्रव्यं तु एकमेव। तदानीं द्रव्यगत दोषाः अपि तत्र प्रसज्येरन्। हिरण्यं यादृशं तादृशमेव खलु मुकुटादिकं भवति। हिरण्यं शुद्धं चेत् शुद्धमेव कुण्डलमुकुटादिकं सृष्टं भवति। मृद्योग्यं चेत् योग्यया मृदा घटशरावादिकं योग्यं रमणीयं च समुत्पन्नं भवति। कारणे एव दोषः अस्ति चेत् कार्ये अपि दोषो भवति। यदि द्रव्यम् एकमेव तर्हि
कार्यगतदोषाः कारणे अपि भवेयुः इत्येवं खलु भवति। अपीतौ तद्वत् प्रसंगात् तद्वदेव इदं भवति इति प्रसंगात् कार्यकारणयोः असमञ्जसं भवति, असामञ्जस्यं भवति इत्यर्थः। यद् कार्यगताः सर्वे एव पुरुषार्थाः ब्रह्मणि प्रसज्येरन्। कुण्डलमुकुटादिषु विद्यमानाः अपुरुषार्थाः, कुण्डलमुकुटादिषु विद्यमानाः अपुरुषार्थाः यथा हिरण्ये, एवं घटशरावादिषु विद्यमानाः दोषाः यथा मृदि मृत्तादृशमासीत् अतः एवमेव उत्पन्नम् इत्येव खलु उच्यते। एवं कृम्यादिष्वपि माक्षिकादिषु विद्यमानदोषाः एव खलु भवेयुः। अतः कार्यगताः सर्वे एव पुरुषार्थाः। एवमत्रापि जगत् कार्यं, ब्रह्म तु कारणं, तर्हि कारणात् कार्योत्पत्तिः। कार्यं तु इदं जगत्, कारणं तु तत् ब्रह्म, उभयं द्रव्यं तु एकमेव, भेदः नास्ति सर्वथा, तदेव एवम् अभूत्। एवञ्चेत् कार्यगताः दोषाः कारणे प्रसज्येरन्। कार्यं विविध आकारं भवति, विकारः अपि ब्रह्मणि आगतं। कार्ये तु दोषाः सन्ति जगति, तेऽपि दोषाः ब्रह्मणि प्रसज्येरन्। अस्मासु वयं सर्वेपि कार्यभूताः, चेतनाचेतनात्मकप्रचेतनाचेतनभूतमेव खलु जगत्। चेतनाचेतनात्मकः प्रपञ्चः, विस्तृतः प्रपञ्चः, तत्र विद्यमानाः दोषाः ब्रह्मणि प्रसज्येरन्। असमञ्जसं भवति। सुवर्णमिव कुण्डलगतविशेषाः, कुण्डलगतविशेषाः यथा सुवर्णे भवन्ति तथा जगद्गतविशेषाः ब्रह्मणि प्रसज्येरन्। ततश्च वेदान्तवाक्यं सर्वम् असमञ्जसं स्यात्। वेदान्तवाक्यं किं वदति? सः सर्वज्ञः, सर्ववित्, यस्य ज्ञानमयं तपः, हेयप्रत्यनीकः, समस्तकल्याणगुणाकरः इत्येवं रूपेण वदति। हेयप्रतिपटत्वं कथं? हेयसहितत्वमेव खलु अभूत् तत्रापि। अपहतपाप्मा इति वदति। पाप्मसम्बन्धः अस्ति जगति। न तस्य कार्यं करणञ्च विद्यते, कारणकरणञ्च विद्यते, न तत्समश्चाभ्यधिकश्च दृश्यते। श्रुतिवाक्यं। तत्समः अपि अन्यो नास्ति, तस्मादधिकः अपि अन्यो नास्ति इत्येवं रूपेण वदति खलु श्रुतिः। तदपि न। जगत् तस्मात् उत्कृष्टमभूत्। तयोरन्यः पिप्पलं स्वात् दत्ति अनश्नन्यो अभिचाकशीति इति वक्ति श्रुतिः। एकस्मिन्नेव शरीरे चेतनाचेतनौ भवतः, द्वौ चेतनौ भवतः, एकः जीवः अपरः ईश्वरः। तत्र चेतनः जीवः यो वर्तते सः अत्रत्यं पाप्मानं सर्वं दोषादिकं भुङ्क्ते। अपरः अभुञ्जानः अनश्नन्यो अभिचाकशीति इत्येवं रूपेण उपपादयति। तत्सर्वं वेदान्तवाक्यादिकं समञ्जसमेव न भवति। अनीशश्चात्मा बध्यते। अयमात्मा अनीशः, भोक्तृभावात् बध्यते। ईशः तु बन्धितो न भवति। अनीशया शोचति मुह्यमानः। एषः शोकमनुभुङ्क्ते, सः शोकं नानुभुङ्क्ते इत्यस्ति। इति एकस्मिन्नेव वस्तुनि येषां परस्परविरुद्धानां प्रसक्तेः, परस्परविरुद्धानाम् अर्थानाम् एकस्मिन्नेव प्रसक्तिर्भवति। अतः वेदान्तवाक्यं सर्वमसि अपि असमञ्जसं स्यात् इत्येवं चेत् अथोच्यते चिदचिदीश्वर चिदचित् वस्तु शरीरकस्य परस्यैव ब्रह्मणः कार्यकारणभावात् शरीरभूत चिदचिद्वस्तुगतत्वाच्च दोषाणां
न शरीरिणि ब्रह्मणि कार्यावस्थे कारणावस्थे च प्रसंगः। स्पष्टं प्रत्युत्तरम् उपपादये। पश्यन्तु, ब्रह्म चिदचिद्वस्तु शरीरं, कार्यं ब्रह्म, कारणमपि ब्रह्म। कार्यावस्थायां ब्रह्म शरीरं किम् अवयवादिकं भवितव्यं खलु। यथा घटस्य कम्बुग्रीवादयः अवयवाः भवन्ति, पटस्य तन्त्वादयः अवयवाः भवन्ति, तद्वत् अस्य अवयवः अपि स्यात्। अवयवः अवयवविशिष्टमेव तत् शरीरं। शरीरविशिष्टः एव सः परमपुरुषः, परं ब्रह्म। परं ब्रह्मैव उपादानकारणं भवति इत्युच्यते। ब्रह्मैव जगदुपादानं, जगदुपादानमिति चेत् निमित्तमपि तदेव। तर्हि स्वयमेव ब्रह्म बहु भवति, स्वयमेव ब्रह्म बहु भवति। यथा एषः कः अष्टपदी, किमुक्तं तत् स्वशरीरगततन्तुः, तस्मात् विशिष्टं गृहवत् तत् पञ्जरादिकं निर्माति खलु। ऊर्णनाभिः, यथा ऊर्णनाभिः सर्जनं करोति, स्वशरीरगतमेव द्रवादिकं वितीर्य तद्विशिष्टम् एकं सृष्टं करोति, सर्जनं करोति। शरीरेण सह तत् सम्बद्धमेव तत्। एवम् एषः परमपुरुषः स्वयमेव बहु भवति। स्वगत चेतनांशमपि विस्तारयति, अचेतनांशमपि विस्तारयति। चेतनांशस्य विस्तारः इति चेत् स्वभावविकारः, अचेतनांशस्य विस्तारः इति चेत् स्वरूपविकारः। विकारः कुत्र भवति इति चेत् शरीरे, न तु शरीरिणि विकारः। शरीरी परं ब्रह्मैव कारणावस्थायां कार्यावस्थायामपि। अतः स्वयम् अहमेव बहु भवामीति इच्छां कृत्वा बहु भवति। नाम परमया कृपया स्वशरीरं स्वशरीररूपेण विद्यमानं चेतनाचेतनं विस्तारयति। चेतनांशस्यापि ज्ञानेन विस्तारः, स्वभावेन विस्तारः। अचेतनांशस्यापि विस्तारः, स्वरूपेण विस्तारः। चिदचिद्वस्तु, अतः एव परं ब्रह्म कीदृशम् इति चेत् चिदचिद्वस्तु शरीरकं, चिदंशः अचिदंशः एताभ्यां द्वाभ्यां विशिष्टं तत् एकं परं ब्रह्म। अतः विशिष्टम् एकं तत्, अविशिष्टम् एकं नास्ति। ज्ञानस्वरूपं तद्ब्रह्म कीदृशम् इति चेत् चेतनाचेतनांशाभ्यां विशिष्टं। स्वस्मात् भिन्नं कर्तुमेव न शक्नोति तथा विद्यमानं तत्। तादृशं विशिष्टम् एकं ब्रह्म जगद्रूपेण भवति, विस्तारं प्राप्नोति। तत्र विस्तारः विकारः शरीरिणि विस्तारः नास्ति, शरीरे विस्तारः। अत एव चिदचिद्वस्तु शरीरकस्य परस्यैव ब्रह्मणः कार्यकारणभावात् परमेव ब्रह्म कारणरूपं, परमेव ब्रह्म कार्यरूपं। कीदृशं परं ब्रह्म? चिदचिद्वस्तु शरीरकं परं ब्रह्म। कारणावस्थायामपि चिदचिद्वस्तुशरीरकं परं ब्रह्म, कार्यावस्थायामपि चिदचिद्वस्तुशरीरकं परं ब्रह्म। ब्रह्मतत्त्वस्यैव विकारः, स्वगतशरीरद्वारा विकारः, स्वस्य विकारः नास्ति। स्वयं परं ब्रह्म शुद्धम् अपहतपाप्मा तत् हेयप्रत्यनीकं समस्तकल्याणगुणाकरं तत् परं ब्रह्म। तस्मिन् विकारः न भवति। विकारः स्वगतशरीरे एव विकारः, नाम
चेतनांशे विकारः अचेतनांशे विकारः शरीरभूत चिदचिद्वस्तु यत् वस्तुगतत्वाच्च तदानीं दोषः कुत्र अस्ति इति चेत् शरीरे वर्तते विकारः कुत्र अस्ति इति चेत् शरीरे वर्तते नाम चेतनांशे विकारः अचेतनांशे विकारः चेतनांशे विकारः कथम् इति चेत् चेतनांशस्य स्वभावे विकारः तदीयं ज्ञानं विकसितं भवति संकुचितं भवति प्रयत्ने विकासः भवति सुखदुःखादिषु विकासः भवति आत्मधर्मे विकारः अचेतनस्य स्वरूपे एव विकारः अचेतनांशः प्रकृतिः तदेव स्वयं विस्तारं प्राप्नोति अतः घटशरावादिकमपि ब्रह्म शरीरकमेव वस्तु अतः जगत् सम्पूर्णमपि ब्रह्म विस्तृतं ब्रह्म स्थूलं ब्रह्म जगद्रूपं ब्रह्म विश्वस्वरूपं ब्रह्म स एव विश्वरूपः परमपुरुषस्य विश्वरूपः इति चेत् कः इति चेत् चेतनाचेतनात्मकप्रपञ्चः यो वर्तते सः परं ब्रह्मतत्त्वस्यैव विस्तारः सर्वस्मिन्नपि परं ब्रह्मैव अन्तर्यामिरूपेण वर्तते तदेव एतस्य विस्तारमकरोत् स्वयं तस्मिन् विद्यमानं सत् तस्य ज्ञायते शरीरस्य पूर्णरूपेण नियमनादिकं करोति यदा लयो भवति तदानीं कारणशरीरं भवति अतः न शरीरिणि ब्रह्मणि कार्यावस्थे कारणावस्थे च प्रसंगः शरीरिणि ब्रह्मणि कुत्रापि कार्यावस्थे कारणावस्थे च दोषप्रसंगः नास्ति शरीरे एव दोषप्रसंगः विकाराद्युत्पत्तिः तदयुक्तं जगद्ब्रह्मणोः शरीरशरीरिभावस्यैव असम्भवात् सम्भवे च ब्रह्मणि शरीरसम्बन्ध निबन्धन दोषाणाम् अनिवार्यत्वात् न हि चिदचिद्वस्तुनोः ब्रह्मणः शरीरत्वं सम्भवति तदयुक्तम् इति पुनः आक्षेपः कर्तुं शक्यते जगद्ब्रह्मणोः शरीरशरीरिभावस्यैव असम्भवात् जगद्ब्रह्मणोः शरीरशरीरिभावः एव न सम्भवति जगत् शरीरं तदन्तर्गतं ब्रह्म शरीरी इति कथं भवति यदि शरीरशरीरिभावः अस्ति तर्हि शरीरगतानां दोषाणां शरीरिणि सम्भवः अस्ति एव घटगतानां दोषाणां मृदि सद्भावः अस्ति एव कुण्डलादिगतानां दोषाणां सुवर्णे उपपादनं क्रियते एव उच्यते अपि सुवर्णे दोषः आसीत् अतः कुण्डलमकुटादिष्वपि एवं रूपेण दोषः दृश्यते तदेव 24 कैरेट् 18 कैरेट् इत्येवं रूपेण उच्यते सुवर्णमेव 18 कैरेट् किं कुर्मः मुकुटादिकमपि तादृशमेव भवति यदि सुवर्णमेव 24 कैरेट् स्यात् तदानीं कुण्डलादिकमपि तादृशम् उत्पन्नमेव भवेत् अतः तत्रैव दोषः इति खलु वक्तव्यम् अतः ब्रह्मणि सम्भवे च ब्रह्मणि शरीरसम्बन्ध निबन्धन दोषाणाम् अनिवार्यत्वात् शरीरसम्बन्धि दोषाः ब्रह्मणि भवेयुरेव न हि चिदचिद्वस्तुनोः ब्रह्मणः शरीर केवलं तावत् किं चिदचिद्वस्तु ब्रह्मणः शरीरं भवति इति कथं क्योंकि शरीरं हि नाम कर्म फलरूप सुख दुःख भोग साधनभूत इन्द्रियाश्रयः पंचवृत्ति प्राणाधीन धारणः पृथिव्यादिभूत संघात विशेषः
तथाविधस्यैव लोकवेदयोः शरीरत्वप्रसिद्धेः। शरीरम् इति चेत् किम्? इन्द्रियादीनाम् आश्रयः शरीरम्। इन्द्रियादिकं किं? भोगसाधनभूतं। किं भोगसाधनं? सुखदुःखादीनां कृते भोगसाधनभूतम् इन्द्रियादिकं। सुखदुःखादिकं कीदृशं? कर्मफलरूपेण आयाति। अस्माकं यत् प्रारब्धं पूर्वार्जितं किमपि कर्म वर्तते तदाधारेण तत् फलरूपेण विद्यमानं यत् सुखदुःखादिकं वर्तते तत् सुखदुःखादीनां भोगः कार्यः मया। तत् साधनभूतं च इन्द्रियादिकम्। इन्द्रियं तस्य आश्रयः एव शरीरम्। एवं पंचधा योऽयं प्राणः वर्तते प्राणापानव्यानसमानोदानरूपेण। प्राणापानव्यानोदानसमानरूपेण तेषां प्राणानां यः आधारः तदेव शरीरं। यदेव खलु शरीरं सः कीदृशः? पाञ्चभौतिकः। पञ्चभूतानां कश्चन सङ्घातविशेषः एव शरीरं। तथाविधस्य अस्य शरीरत्वं यत् शरीरत्वरूपेण लोके प्रसिद्धिः अस्ति। वेदः अपि पाञ्चभौतिकं शरीरमिति वक्ति। इन्द्रियाश्रयः शरीरमिति वक्ति। पञ्चवत्यप्राणानाम् आश्रयः शरीरमिति वक्ति। तेषां धारणमत्रैव खलु भवति। लोकेपि एवमेव जानन्ति। किं नाम शरीरम्? इन्द्रियाश्रयः शरीरमित्येव वदन्ति। कः किं शरीरम् इति चेत् प्राणापानरूपेण वर्तते खलु वायुः, अथवा धनञ्जयादिरूपेण दशविधवायुः अस्ति खलु, तस्य आश्रयः एव शरीरमिति वदन्ति। एवमेव खलु वदन्ति। प्राणापानव्यानोदानसमानरूपेण विद्यमानानां वायूनाम् आश्रयस्थानं शरीरम् इत्येव लोकः अपि वक्ति, जनः अपि। शरीरं नाम किं? पाञ्चभौतिकम् इत्येव वदन्ति। पञ्चभूतात्मकं घनीभूतं यद्वर्तते दृश्यते इदानीं एतदेव शरीरमिति खलु वदन्ति। लोके वेदे च पाञ्चभौतिकं शरीरम्, इन्द्रियाश्रयं शरीरम्, प्राणानाम् आधारः शरीरम् इत्येव प्रसिद्धिरस्ति। एतत् शरीरापेक्षया परमात्मा परं ब्रह्म इत्येवं रूपेण कारणरूपेण उच्यमानं किम् इति चेत् श्रुतिर्वक्ति। किमिति? हेयप्रत्यनीकः समस्तकल्याणगुणाकरः इति। हेयप्रत्यनीकः प्रतिभटः इति वदति। हेयगुणसम्बन्धः अपि ईषदपि नास्ति इति खलु वक्ति श्रुतिः। किं वक्ति? अपहतपाप्मा, विजरः, विमृत्युः, विशोकः, अधिघत्सः, अपिपासः, सत्यकामः, सत्यसङ्कल्पः इत्यादिरूपेण उपपादयति। अनश्नन्योऽभिचाकशीति इति वक्ति। कर्मफलभोगः अस्य नास्ति परमात्मनः परं ब्रह्मतत्त्वस्य कृते इति वक्ति श्रुतिः। एतत् शरीरमेव तत्कृते नास्ति। अपाणिपादो जवनो गृहीता, पाणिपादादिकं नास्ति। जवः वेगः अस्ति। अचक्षुः, चक्षुरादिकमेव तत्कृते नास्ति। अकर्णः शृणोति सः परमात्मा। तर्हि कर्णाद्याश्रयत्वं भवति वा तस्मिन्? तर्हि इदमेव परं ब्रह्म इति वदति चेत् कथं भवति? एवं प्राणाधारः अपि तस्य कृते नास्ति। प्राणाधारत्वम् अस्माकम्। अप्राणो ह्यमनाः शुभ्रः। प्राणाधीनशरीरत्वं तत्कृते नास्ति। मनोधीन
यदि अनुभवादिकं तत्कृते नास्ति अप्राणः प्राणरहितः अयं मनोरहितः अयं परमात्मा तर्हि एतत् सर्वं तत्कृते शरीरमिति उच्यते चेत् इत्यादिभिः कर्म तत्फल भोगयोः अभावात् कर्मापि नास्ति कर्मफल भोगोऽपि तत्कृते नास्ति एवम् इन्द्रियादीनभोगः अपि नास्ति इन्द्रियाश्रयत्वं किमर्थं शरीरमिति चेत् इन्द्रियादीनाम् आश्रयः शरीरमिति चेत् पञ्चभौतिककर्मफलभोगसाधनरूपेण विद्यमान इन्द्रियादीनाम् आश्रयः कर्मफल कर्मैव नास्ति कर्मफलभोगः अपि नास्ति तत्कृते तादृश इन्द्रियादीनाम् आश्रयत्वं शरीरत्वं परमपुरुषस्य कृते भवति वा भवान् वदति जगच्छरीरः परमात्मा इति कथं भवति अशरीरः सः सशरीरः इत्येवं रूपेण उपपाद्यते चेत् कथं तत् सङ्गच्छते एवं प्राणवत्व अभावाच्च अप्राणाः प्राणवत्वमपि तत्कृते नास्ति सप्राणः अयं जीवः इदं शरीरमपि प्राणसहितं भवति चेदेव जीवितं भवति अन्यथा सः अपि न भवति परन्तु परमपुरुषः अप्राणः अमनाः प्राणवत्वाभावाच्च न तं प्रति चेतनाचेतनयोः शरीरत्वं तं प्रति चेतनाचेतनयोः शरीरत्वमेव न सम्भवति खलु भवान् किं वदति चेतनाचेतनशरीरकं परं ब्रह्म इति वदति शरीरी सः इति वदति कारणावस्थायामपि शरीरी कार्यावस्थायामपि शरीरी कारणावस्थायामपि चेतनम् अचेतनमेव तत्कृते शरीरं कार्यावस्थायामपि चेतनम् अचेतनमेव तत्कृते शरीरं कारणावस्थायां चेतनम् अचेतनं च सूक्ष्मरूपेण विद्यमानं कार्यावस्थायां चेतनम् अचेतनं च स्थूलरूपेण विद्यमानं स्थूलांशः कारण चेतनस्य स्वभावविकारः स्थूलांशः अचेतनस्य स्वरूपविकारः इत्यादिरूपेण कल्पना कोटिरेव खलु भवद्भिः निर्मीयते चेतनाचेतनशरीरत्वं तत्कृते सम्भवत्येव न यतोहि अप्राणः अमनाः इत्यादिरूपेण स्पष्टरूपेण श्रुतिः वक्ति अपाणिपादः इत्यादिरूपेणापि उपपाद्यते शरीरं नाम इन्द्रियादीनाम् आश्रयत्वं शरीरं नाम प्राणादीनाम् आधारत्वं शरीरं नाम पृथिव्यादिभूतसङ्घातविशिष्टत्वं तत् कथं भवति तत्र अतः न तं प्रति चेतनाचेतनयोः शरीरत्वं न च अचेतनव्यष्टिरूप तृणकाष्ठादीनां समष्टिरूपस्य भूतसूक्ष्मस्य च इन्द्रियाश्रयत्वादि सम्भवति भूतसूक्ष्मस्य पृथिव्यादिसङ्घातत्वं च न विद्यते चेतनस्य तु ज्ञानैकाकारस्य सर्वमेतन्न सम्भवति इति नतरां शरीरत्वसम्भवः अचेतनव्यष्टिरूपतृणकाष्ठादीनाम् अचेतनं समष्टिरूपेण चतुर्मुखब्रह्मादिरूपेण भवति इति उच्यते चेदपि व्यष्टिसृष्टिं पश्यन्तु तृण काष्ठ कुड्म कुसूल इत्यादिरूपेण भिन्नरूपेण भवति व्यष्टिसृष्टौ तृणकाष्ठादीनाम् अपि समष्टिरूपस्य भूतसूक्ष्मस्य च समष्टिरूपेण वदति चेत् तदानीं भूतसूक्ष्मं तस्य च यत् इन्द्रियाश्रयत्वादीनि सम्भवति शरीरत्वम् इति वक्तव्यम् इन्द्रियाश्रयत्वं शरीरम् इन्द्रियाश्रयत्वम् एतस्य सम्भवति
तृणकाष्ठादीनाम् इन्द्रियाश्रयित्वं वदन्तु तत् शरीरमेव न भवति। समष्टि अवस्थायामपि इन्द्रियाश्रयित्वं नास्ति तस्मिन्। व्यष्टौ समष्टौ अपि नाम विस्तृतप्रपञ्चे सूक्ष्मप्रपञ्चे अपि सूक्ष्म अवस्थायामपि कारणावस्थायां कार्यावस्थायामपि शरीरत्वमेव न सम्भवति अचेतनांशस्य। किं नाम शरीरम्? इन्द्रियाश्रयित्वम्। इन्द्रियाश्रयित्वं नास्ति तृणकाष्ठादीनां कृते। पाषाणादीनां कृते प्राणाधारत्वमपि नास्ति। तदेव स्पष्टैः पश्यन्तु। भूतसूक्ष्मस्य पृथिव्यादिसङ्घातत्वमपि न विद्यते। भूतसूक्ष्मं चेत् कारणावस्थायां विद्यमानं तत्तु भिन्नभिन्नमेव भवति। तत्तु पाञ्चभौतिकत्वमपि नास्ति प्रकृतौ। कार्ये एव पाञ्चभौतिकत्वं। पञ्चभूतात्मकसृष्टिः कदा? व्यष्टौ एव खलु। व्यष्टिसृष्टौ एव खलु। सर्वं पदार्थजातं पाञ्चभौतिकं कदा? व्यष्टिसृष्टौ। तृणकाष्ठादिरूपेण यदा भवति तदानीं भूतसूक्ष्मावस्थायां पाञ्चभौतिकत्वमस्ति वा? पञ्चभूतात्मकमेव नास्ति। तर्हि पञ्चभूतात्मकमेव नास्ति चेत् पाञ्चभौतिकं शरीरम् इति खलु उक्तं, तदपि न सम्भवति। पश्यन्तु, शरीरस्य लक्षणं किं? पाञ्चभौतिकत्वं शरीरस्य लक्षणं, पञ्चभूतात्मकत्वं, प्राणाधारत्वम्, इन्द्रियाश्रयत्वम् इति अङ्गीकृत्य यदि वयं शरीरस्य लक्षणं चिन्तयामः तर्हि चेतनाचेतनप्रपञ्चः कारणावस्थायां कार्यावस्थायामपि शरीरं भवति इति उच्यते खलु। तन्न सम्भवति। कार्यावस्थायामपि तृणकाष्ठादिषु इन्द्रियाश्रयत्वं नास्ति। भूतसूक्ष्मावस्थायामपि इन्द्रियाश्रयत्वं नास्ति तृणकाष्ठादिषु। सूक्ष्मावस्थायामपि प्रकृतौ अपि एवं पाञ्चभौतिकत्वमपि व्यष्टिसृष्टौ एव भवति, समष्टिसृष्टौ नास्ति पुनः। अतः शरीरमेव न भवति चेत्, इदं शरीरम् इति वक्तव्यं चेत् तद् ब्रह्म शरीरमेव न भवति खलु। शरीरलक्षणमेव न सङ्गच्छते अत्र। अतः ब्रह्मशरीरशरीरिभावः एव अनयोः न सङ्घटते। चेतनस्य च ज्ञानैकाकारस्य, चेतनं किं? ज्ञानैकाकारं जीवः, तदपि शरीरमिति खलु उच्यते भवता। तस्य पाञ्चभौतिकत्वमस्ति वा चेतनस्य? चेतनः पाञ्चभौतिकः पञ्चभूतात्मकः इति वक्तुं न शक्यते। चेतनः प्राणाधारः इत्येवं रूपेण वक्तुं न शक्यते। प्राणापानाद्य आधारः इत्यपि वक्तुं न शक्यते। चेतनः इन्द्रियाद्याधारः इत्येवं रूपेण आश्रयः इत्यपि वक्तुं न शक्यते। इन्द्रियाद्याश्रयत्वम् एतस्मिन्नेव भवति, तस्मिन् नास्ति। अतः चेतनज्ञानैकाकारस्य एतत् किमपि न सम्भवति। नाम इन्द्रियाद्याश्रयत्वमपि न सम्भवति, प्राणाद्याधारत्वमपि न सम्भवति, धारणत्वमपि न सम्भवति, एवं पाञ्चभौतिकत्वमपि न सम्भवति इति। चेतनस्य तु सर्वथा शरीरत्वं न सम्भवति। शरीरत्वमेव न भवति चेत् यत् ब्रह्मशरीरम् इत्येवं रूपेण उक्त्वा तयोः शरीरशरीरिभावः सङ्गच्छते इत्येवं रूपेण कथं वा उपमानयितुं शक्यते? न च भोगायतन न शरीरस्य लक्षणम् एवं मास्तु। भोगस्य आयतनं शरीरम् इत्येवं रूपेण वदामः। भोगस्य आयतनं तु आत्मा चेतनः स तु भवत्येव खलु। शरीरत्वम् इति शरीरत्वसम्भवः भोगायतनेषु रेष्मादिषु अपि शरीरत्वादिप्रसक्तिः। एवं चेत् भोगस्य आयतनं भोगस्य आश्रयः कः? रेष्मा गृहम्, आश्रमः गृहं, राज्ञः आस्थानं भोगस्य आश्रयः, तदपि शरीरम् इति स्यात्। तस्य तु शरीरम् इत्येवं रूपेण उच्यते, आश्रयस्थानम् इत्येवं रूपेण उच्यते। अतः भोगस्य आश्रयः अत्रैव खलु भवति एतस्मिन् शरीरे। अतः शरीरमिति वदामः इति चेत्
भोगायतनत्वरूपशरीरत्वलक्षणमपि एतस्मिन् वक्तुं न शक्यते। भोगायतनत्वरूपशरीरत्वं वेश्मादिष्वपि सम्भवति। वेश्मादिषु शरीरत्व अप्रसिद्धेः भोगायतनत्वं एवं नास्ति, क्षम्यतां। भोगस्य आयतनम् आश्रयः, भोगायतनत्वम् एतस्मिन् अस्ति जीवे, परन्तु भोगायतनत्वं वेश्मे गृहे न सम्भवति। गृहं भोगस्य भोगमेव कर्तुं न शक्नोति खलु। गृहे विद्यमानः अपरः चेतनः भोगं कर्तुं शक्नोति, परन्तु भोगस्य आयतनं तु तन्न भवितुमर्हति। शरीरे सति भोगः, भोगायतनत्वं शरीरत्वमिति चेत् एतत् सम्पूर्णं भूमण्डलं ब्रह्मशरीरमिति चेत् सम्पूर्णं भूमण्डलं भोगस्य आयतनं भवेत्। तादृशं भोगायतनत्वम् एतस्मिन् न सम्भवति, वेश्मादिषु न सम्भवति। तदानीं वेश्मादिकं गृहादिकम् आरामादिकं अचेतनवस्त्वादिकं भोगस्य आयतनम् इत्येवं रूपेण वक्तुं न शक्यते। यत्र वर्तमानस्यैव सुखदुःखोपभोगः तदेव भोगायतनम् इति चेत् न परकायप्रवेश जन्म सुख दुःख उपभोगायतनस्य परकायस्य प्रविष्टशरीरत्व अप्रसिद्धेः। शरीरस्य तु स्वतः सिद्ध नित्य निरतिशय आनन्दस्य भोगं प्रति चिदचिदोः आयतनत्व नियमो न सम्भवति। एतेन भोगसाधनमात्रस्य शरीरत्वं प्रत्युक्तम्। यत्र वर्तमानस्यैव सुखदुःखोपभोगः अत्र अस्ति, अतः अत्रैव सुखदुःखोपभोगः, अतः अस्य कृते एतत् शरीरम्। यत्र वर्तमानस्य यस्मिन् शरीरे वर्तमानस्य सुखदुःखयोः उपभोगः तत्कृते शरीरम्। अस्मिन् शरीरे अहमस्मि, अहमत्र विद्यमानः एव सुखदुःखयोः उपभोगं करोमि, अतः मत्कृते एतत् शरीरम्। एवं चेत् यत्र वर्तमानस्य यत्कृते शरीरमिति चेत् परकायप्रवेशं करोति, तत्र वर्तते, तदानीं तस्य शरीरं भवति वा? न, तत्तु अन्यस्य शरीरम्। अत एव परकायप्रवेशः इति उच्यते, अन्यथा स्वकायप्रवेशः इति उच्येत। यत्र वर्तमानस्य यस्य भोगः इति उच्यते, अन्यत्र वर्तमानस्यापि भोगः भवति तत्र। अतः स्पष्टयन्ति परकायप्रवेश जन्म प्रवेश जन्म सुख दुःख उपभोग आयतनस्य परकायस्य प्रविष्टशरीरत्व अप्रसिद्धेः। तदानीं तस्य अन्यस्य शरीरे प्रवेशः इत्येतत् न प्रसिद्ध्यति, परकायप्रवेशः इत्येव न भवेत्। सुखदुःख उपभोगस्य आयतनं यत्र वर्तमानस्य इत्युच्यते, तर्हि तदपि एतस्य शरीरमिति स्यात्। तदपि एतस्य शरीरमिति तु नाङ्गीक्रियते, यतोहि स्वशरीरं परित्यज्यैव सः परस्य कायं प्रविशति। ईश्वरस्य तु स्वतः सिद्ध नित्य निरतिशय आनन्दस्य भोगं प्रति ईश्वरः सः नित्य निरतिशय आनन्दस्वरूपः, तत्कृते भोगं प्रति आयतन नियमः एव नास्ति। परमपुरुषः ईश्वरः परं ब्रह्म, तत्कृते आयतनम् अपेक्षितं वा? नापेक्षितं। किमर्थं नापेक्षितम् इति चेत् नित्यानन्दः सः। आयतननियमः अस्मत्कृते, यदा अस्मत्कृते आयतनं लब्धं भवति तदानीमेव वयं सुखदुःखयोः उपभोगं कुर्मः, अन्यथा इतस्ततः अटामः। परमपुरुषस्य कृते तु एषः नियमः एव नास्ति। अतः स्पष्टे चिदचिदोः आयतनत्वनियमः स्वतः सिद्ध नित्य निरतिशय आनन्दस्य भोगं प्रति चिदचिदोः आयतनत्वनियमः नास्ति। तत्कृते चिदचिदेव आयतनरूपेण भवेत् इति नियमो नास्ति।
तद् भवति चेदेव सः आनन्दं भुङ्क्ते इति नास्ति। स्वतः आनन्दस्वरूपः सः, जीवः अपि स्वतः आनन्दस्वरूपः एव। स्वकीय कर्मबन्धेन एवं रूपेण सः अचित्सम्बन्धं प्राप्नोति, तदानीं सुखदुःखादिकं भुङ्क्ते। एवञ्च परमपुरुषः तत्कृते आनन्दः इत्याकारकः चिदचिदोः आयतनत्वनियमेन भवति इति तु न वक्तुमेव शक्यते। अतः यद् भोगायतनत्वं यद् अतः एव हेतोः भोगसाधनमात्रस्य शरीरत्वं प्रत्युक्तं। भोगस्य आयतनरूपेण साधनरूपेण अस्य शरीरत्वम् इत्येतत्तु प्रत्युक्तं निरस्तमेव भवति। अथ मतं यदिच्छाधीनस्वरूपस्थितिप्रवृत्ति यत् तत्तस्य शरीरम् इति सर्वस्य ईश्वरेच्छाधीनस्वरूपस्थितिप्रवृत्तित्वेन ईश्वरशरीरत्वं सम्भवति इति तदपि न साधीयः। अहमस्मि, मदिच्छाधीनम् इदं सम्पूर्णं पाञ्चभौतिकं शरीरं मदीयं। मदिच्छा अनुगुणरूपेण एतस्य स्वरूपं भवति। मदिच्छा अनुगुणत्वेन रूपेण अस्य प्रवृत्तिः भवति। अस्य शरीरस्य प्रवृत्तिः अहमिच्छामि चेत् अहं गच्छामि, अहमिच्छामि चेत् पाठयामि, अहमिच्छामि चेत् तूष्णीं भवामि। एवमेव खलु अस्ति। एवम् ईश्वर इच्छाधीन प्रवृत्तिस्वरूपादिकं सर्वस्य प्रपञ्चस्य अस्ति। अतः ईश्वराधीनम् इति ईश्वर शरीरमिदम् इति वदामः। यदिच्छाधीनस्वरूपस्थितिप्रवृत्ति यस्य भवति तत् तस्य शरीरं। मदिच्छाधीनस्वरूपस्थितिप्रवृत्ति अस्य पाञ्चभौतिकस्य शरीरस्य भवति। अतः मम शरीरमिदम्। एवं भगवदिच्छाधीनस्वरूपस्थितिप्रवृत्तिसमस्तस्य चिरचिदात्मकस्य प्रपञ्चस्य कृते भवति। अतः चिरचिदात्मकप्रपञ्चरूपेण परिदृश्यमानम् इदं निखिलं जगत् ईश्वरस्य शरीरम् इति किमर्थं न स्यात् इति कदाचित् उच्येत, तदपि न साधीयः। कुतः? शरीरतया प्रसिद्धेषु चेतनेच्छायत्तस्वरूपत्वाभावात् रुग्णशरीरस्य तदिच्छाधीनप्रवृत्तित्वाभावात् मृतशरीरस्य तदायत्तस्थितित्वाभावाच्च सालभञ्जिकादिषु चेतनेच्छाधीनस्वरूपस्थितिप्रवृत्तिषु तच्छरीरत्व अप्रसिद्धेश्च चेतनस्य नित्यस्य ईश्वरेच्छायत्तस्वरूपत्वाभावाच्च न तच्छरीरत्वसम्भवः। यदिच्छाधीनस्वरूपस्थितिप्रवृत्ति यत् तत्तस्य शरीरमिति चेत् मदिच्छाधीनस्वरूपस्थितिप्रवृत्ति अस्य भवेत्, तदानीं मत्कृते रुग्णता न भवेदिति अहम् इच्छामि तर्हि भवति वा? भवत्येव। मदिच्छाधीनं तत् नास्ति, मदिच्छा अनधीनमेव वर्तते। मदिच्छाधीनस्वरूपस्थितिप्रवृत्ति इति चेत् रुग्णादिशरीरेषु मदिच्छा मम इच्छा अस्ति रोगः एव न भवेत्, रोगसन्दर्भेऽपि खादनादिकं भवेदिति इच्छामि तर्हि भवति वा? न भवत्येव। अतः तत् स्पष्टयन्ति रुग्णशरीरस्य तदिच्छाधीन प्रवृत्तित्व अभावात् स्व इच्छाधीन प्रवृत्ति नास्ति। मृतशरीरमस्ति, तत्र तदिच्छाधीन स्वरूपस्थित्यादिकमस्ति वा? नास्ति। शरीरं तु मृतं, तत्र तु तदधीनत्वमपि नास्ति तस्य। सः गतवान् एव, तस्मात् तदायत्तस्थितित्वमेव न सम्भवति मृतशरीरे। एवं सालभञ्जिका वर्तते, तदपि शरीररूपेण भवति, तदिच्छाधीनं नास्ति। अहं यथा सञ्चालयामि तथा भवति तत्। सालभञ्जिकादिषु चेतनेच्छाधीनस्वरूपस्थितिप्रवृत्तिषु तत्तच्छरीरत्व अप्रसिद्धेषु
यदि मदिच्छादीनं सालभञ्जिका प्रवर्तते अतः तर्हि तद् मत्शरीरं वा? अत्र एकं चित्रं आयाति खलु, नर्तनादिकं कारयति, किम् उच्यते? सूत्रधाररूपेण हस्ते संस्थाप्य कटपुतली इत्येवं रूपेण उच्यते खलु। तत्र सूत्राधारित मूर्तिसञ्चालनादिकं भवति, स्वरूपसञ्चालनादिकं भवति। तदानीं मदधीन इच्छाधीन स्वरूपप्रवृत्त्यादिकं भवति तत्र। तर्हि तत् मम शरीरं वा? यस्य इच्छाधीन स्वरूपप्रवृत्त्यादिकं यस्य वर्तते तत् तस्य शरीरमिति चेत् सालभञ्जिकादिकमपि मदिच्छाधीनप्रवृत्त्यादिकं करोति इति कृत्वा तदपि मम शरीरमिति स्यात्, न भवति एवं रूपेण। अतः शरीरलक्षणम् अत्रापि न सम्भवत्येव इत्यर्थः। चेतने च तच्छरीरत्व अप्रसिद्धेश्च चेतनस्य नित्यस्य ईश्वरेच्छायत्तस्वरूपत्वाभावाच्च न तच्छरीरत्वसम्भवः। चेतनस्य नित्यस्य, नित्यः अयं चेतनः, तस्य ईश्वरेच्छायत्तस्वरूपत्व अभावाच्च न तच्छरीरत्वसम्भवः। ईश्वरेच्छायत्तस्वरूपादिकं येषः न करोति, स्वाधीनं स्वइच्छानुगुणमेव किमपि करोति, अतः ईश्वराधीनत्वमपि अस्य नास्ति एव। ईश्वराधीनत्वं चेत् ईश्वरस्य शासनं यथा वर्तते तथैव कुर्यात्, तथैव करोमि वा? तदीयशासनादिकम् ईदृशं वर्तते इति अहं शास्त्रानुगुणं जानामि चेदपि तथा न करोमि। उच्यते खलु, यथा भवताम् आदेशः तथा मया नानुष्ठीयते। जानामि धर्मं न च मे प्रवृत्तिः, जानाम्यधर्मं न च मे निवृत्तिः। अहम् अधर्ममिति जानामि, तथापि तस्मात् निवृत्तो न भवामि, तत्र प्रवृत्तो भवामि। एषः धर्मः इति जानामि, परन्तु तत्र प्रवृत्तो न भवामि, अपि तु निवृत्तो भवामि। अतः भगवदधीनरूपेण मदीय प्रवृत्त्यादिकं भवति इति तु नास्ति। अतः अहं तस्य शरीरं कथं भवामि? ईश्वरस्य इदं शरीरम् इति चेत् तदानीम् ईश्वरेच्छानुगुणमेव प्रवृत्त्यादिकं मदीयं भवेत्। तथा भवति वा? न भवति। ईश्वरः इच्छति सर्वेपि मनुजाः सन्मार्गे प्रवर्तयेयुः, प्रवृत्ताः भवेयुः इति। किं वयं सन्मार्गे प्रवृत्ताः भवामः? न भवामः, अपि तु अस्मदिच्छानुगुणमेव कुमार्गे एव प्रवृत्ता भवामः। अतः इदं तच्छरीरम् इति वक्तुमपि योग्यं नास्ति। न तच्छरीरत्वसम्भवः, तच्छरीरत्वसम्भवः अस्य नास्त्येव। च यदेकनियाम्यं यदेकधार्यं यस्यैव शेषभूतं तत् तस्य शरीरम् इति वाच्यं क्रियादिषु व्यभिचारात्। यदेकनियाम्यं यदेककार्यं यदेकशेषभूतं, यस्य शेषभूतं, यस्य नियाम्यं वर्तते, यस्य कार्यं वर्तते, तत् तस्य शरीरम्। परमपुरुषकार्यमिदं, परमपुरुषनियाम्यमिदं, परमपुरुषशेषभूतमिदम्। अतः इदं तस्य शरीरमिति वदामः। यत्क्रियादिषु व्यभिचारात्, तद्यथा उक्तं भगवता यथा उक्तं तथा वयं कुर्मः वा? न कुर्मः। नियाम्याः वयं न भवामः। तन्नियमनम् अन्यरीत्या वर्तते, अस्माकं क्रियादिकम् अपररीत्या वर्तते। अतः अस्मदीयमिदम् अचेतनं शरीरमपि तच्छरीरमेव न भवितुमर्हति। अतः क्रियादिषु व्यभिचारात्। अशरीरं शरीरेषु अपाणिपादो जवनो गृहीता इत्यादिभिश्च ईश्वरस्य शरीराभावः प्रतिपाद्यते।
अशरीरं शरीरेष्वस्थितम् इति वदति। सः कः? परं ब्रह्म कीदृशम्? अशरीरम्। अशरीरं तत् शरीरे अवस्थितं, तत्कृते शरीरं नास्ति। इतोपि स्पष्टं वदति, सः अपाणिः, सः अपादः। पाणिपादादिकमस्ति चेत् शरीरं, पाणिपादादिकमेव नास्ति चेत् शरीरं भवति वा? तत्कृते शरीरमेव नास्ति। ईश्वरस्य कृते शरीरमेव नास्ति चेत् जगच्छरीरः ईश्वरः इति कथमुच्यते? अहं तस्य शरीरमिति कथमुच्यते? अतः इत्यादिभिश्च ईश्वरस्य शरीर अभावः प्रतिपाद्यते। शरीरवृत्तिः, शरीरमेव नास्ति तत्कृते, सः शरीरः। अतः जगद्ब्रह्मणोः शरीरशरीरभावस्य असम्भवः। अतः जगद्ब्रह्मणोः शरीरशरीरभावः एव न सम्भवति। तत्सम्भवे च ब्रह्मणि दोषप्रसङ्गे। यदि हठात् शरीरमस्ति इति वदन्ति तर्हि शरीरगतानां दोषाणां शरीरिणि सम्भवः। यथा शरीरगतानां दोषाणां शरीरे स्थितिः, शरीरिणि अवस्थानम् अस्मासु उच्यते खलु। अहम् अयं लघुः, अयं दुष्टः, अयं दूषितः, अयं रुग्णः। रोगः शरीरे अस्ति, तथापि रोगी अयम् इति खलु उच्यते। अतः शरीरशरीरभाव, शरीरमेव नास्ति, शरीरमस्ति इति उच्यते चेदपि यत् शरीरगतदोषः शरीरिणि सम्भवत्येव। ब्रह्मकारणवादे वेदान्तवाक्यानाम् असामञ्जस्यम्। एवञ्च ब्रह्मकारणवादः यदुच्यते तत्र वेदान्तवाक्यानामपि सर्वथा सामञ्जस्यमेव न भवति इत्येवं रूपेण पुनः आक्षेपे सति तत्रोत्तरम् इति न तु दृष्टान्तभावात् इति चेत् न। कुतः दृष्टान्तभावात्? तत्कथमिति अग्रिमे अध्याये।